ओम श्री कमला महाविद्यायै नमः। आज आप दिव्य शक्तिशाली तंत्रोक्त कमला कवच और श्रवण करने वाले हैं। माता भगवती कमला 10 महाविद्याओं में से एक है और प्रमुख महाविद्या मानी जाती है। इनका कवच जो व्यक्ति पाठन करता है या श्रवण करता है उसको समस्त प्रकार के शत्रुओं के ऊपर विजय प्राप्त होती है। साथ ही धन और सौभाग्य की प्राप्ति होती है। धन आगमन के मार्ग खुल जाते हैं। घर से, परिवार से या वंशावली से नकारात्मक ऊर्जाओं का वास दूर हो जाता है। समस्त प्रकार की ग्रह बाधाएं शांत होती हैं और हर प्रकार की व्याधि, संकट, विघ्न, विपत्ति से हमारी सुरक्षा होती है। समस्त प्रकार के रोग दोष दूर होते हैं। चलिए श्रवण करते हैं पूर्ण 7 बार कमला महाविद्या दिव्य कवच और माता भगवती पराशक्ति महालक्ष्मी महाविद्या कमला का आशीर्वाद प्राप्त करते हैं। सुनते रहिए और कृपा प्राप्त करिए। ओम अस्य श्री महालक्ष्मी मंत्रस्य भगुऋषिः निवृच्छन्दः श्री महालक्ष्मी देवता ह्रीं बीजं ह्रीं शक्तिः ऐं कीलकं श्रीलक्ष्मीप्रीत्यर्थे जपे विनियोगः। ध्यानम् ओम कान्त्या काञ्चन सन्निभां हिमगिरि प्रख्यै चतुर्भिर्गजैः अस्तोत्क्षिप्त हिरण्मयामृतघटैः राशिच्यमानां श्रियं बिभ्राणां परमब्जयुग्मभयं हस्तैः किरीटोज्ज्वलां क्षौमाबद्धनितम्बबिम्बलसितां वन्दे चिन्तस्थिताम्। ॐ ऐं ह्रीं श्रीं क्लीं हसौः जगत्प्रसूत्यै नमः। कवचं लक्ष्मी मे चाग्रतः पातु कमला पातु पृष्ठतः नारायणी शीर्षदेशे सर्वाङ्गे श्रीस्वरूपिणी रामपत्नी प्रत्यङ्गे तु सदावतु रमेश्वरी विशालाक्षी योगमाया कौमारी चक्रिणी तथा जयदात्री धनदात्री आसाक्षमालिनी शुभा हरिप्रिया हरिरामा जयंकरी महोदरी कृष्णपरायणा देवी श्रीकृष्णमनोमोहिनी जयंकरी महारौद्री सिद्धिदात्री शुभंकरी सुखदा मोक्षदा देवी चित्रकूटनिवासिनी भयं हरेत् सदा पायात् भवबन्धात् विमोचयेत्। कवचं तु महापुण्यं यः पठेत् भक्तिसंयुतः त्रिसन्ध्यमेकसन्ध्यं वा मुच्यते सर्वसङ्कटात्। पठनं कवचस्यास्य पुत्रधनविवर्धनं भीतिविनाशनं चैव त्रिषु लोकेषु कीर्तितं। भूर्जपत्रे समालिख्य रोचना कुङ्कुमेन तु धारणात् गलदेशे च सर्वसिद्धिर्भविष्यति। अपुत्रो लभते पुत्रं धनार्थीं लभते धनं मोक्षार्थी मोक्षमाप्नोति कवचस्य प्रसादतः। गर्भिणीं लभते पुत्रं वन्ध्या च गर्भिणी भवेत्। धारयेद्यदि कण्ठे च अथवा वामबाहुके यः पठेन्नियतो भक्त्या चैव विष्णुवद् भवेत्। मृत्युव्याधिमयं तस्य नास्ति किञ्चिन्महीतले। पठेद्वा पाठयेद्वापि शृणुयाच्छावयेदपि सर्वपापविमुक्तस्तु लभते परमां गतिं। विपतिसङ्कटे घोरे तथा च गहने वने राजद्वारे च नौकायां तथा चारणमध्यतः पठनाद्धारणादस्य जयमाप्नोति
प्राप्नोति निश्चितम् अपुत्रा च तथा वन्ध्या त्रिपक्षं शृणुयादपि सुपुत्रं लभते सातु दीर्घायुष्कं यशस्विनं शृणुयाद्यः शुद्धबुद्ध्या गौमासौ विप्रवक्रतः सर्वान् कामानवाप्नोति सर्वबन्धात् विमुच्यते मृतवत्सा जीववत्सा ऋगुयाद्याद रोगी रोगाद् विमुच्येत पठनन्मासमध्यतु लिखित्वा भूर्जपत्रे च अथवा ताडपत्रके स्थापयेन्नियतं गेहे नाग्निचौरभयं क्वचित् शृणुयाद् धारयेद्वापि पठेद्वा पाठयेदपि यः पुमान् सततं तस्मिन् प्रसन्ना सर्वदेवताः बहुना किमिहोक्तेन सर्वजीवेश्वरेश्वरी आद्या शक्तिः सदा लक्ष्मी भक्तानुग्रहकारिणी धारके पाठके चैव निश्चला निवसेत् ध्रुवम् ॐ कमलाय नमः ॐ कमलाय नमः ॐ कमलाय नमः ॐ ऐं ह्रीं श्रीं क्लीं हसौ जगत्प्रसूत्यै नमः ॐ अस्य श्रीमहालक्ष्मीमन्त्रस्य रघुऋषिः निवृच्छन्दः श्रीमहालक्ष्मीदेवता ह्रीं बीजं ह्रीं शक्तिः ऐं कीलकं श्रीलक्ष्मीप्रीत्यर्थे जपे विनियोगः ध्यानम् ॐ कान्त्या काञ्चनसन्निभां हिमगिरि प्रख्यैश्चतुर्भिर्गजैः हस्तोत्क्षिप्तहिरण्मयामृतघटैः रासिच्यमानां श्रियं बिभ्राणां परमब्जयुग्मभयं हस्तैः किरीटोज्ज्वलां क्षौमाबद्धनितम्बबिम्बलसितां वन्दे चिन्तस्थिताम् ॐ ऐं ह्रीं श्रीं क्लीं हसौ जगत्प्रसूत्यै नमः कवचं लक्ष्मी मे चाग्रतः पातु कमला पातु पृष्ठतः नारायणी शीर्षदेशे सर्वाङ्गे श्रीस्वरूपिणी रामपत्नी प्रत्यङ्गे तु सदावतु रमेश्वरी विशालाक्षी योगमाया कौमारी चक्रिणी तथा जयदात्री धनदात्री आसाक्षमालिनी शुभा हरिप्रिया हरिरामा जयङ्करी महोदरी कृष्णपरायणा देवी श्रीकृष्णमनोमोहिनी जयङ्करी महारौद्री सिद्धिदात्री शुभङ्करी सुखदा मोक्षदा देवी चित्रकूटनिवासिनी भयं हरेत् सदा पायात् भवबन्धात् विमोचयेत् कवचं तु महापुण्यं यः पठेत् भक्तिसंयुतः त्रिसन्ध्यमेकसन्ध्यं वा मुच्यते सर्वसङ्कटात् पठनं कवचस्यास्य पुत्रधनविवर्धनं भीतिविनाशनं चैव त्रिषु लोकेषु कीर्तितं भूर्जपत्रे समालिख्य रोचना कुङ्कुमेन तु धारणात् गलदेशे च सर्वसिद्धिर्भविष्यति अपुत्रो लभते पुत्रं धनार्थीं लभते धनं मोक्षार्थी मोक्षमाप्नोति कवचस्य प्रसादतः गर्भिणीं लभते पुत्रं वन्ध्या च गर्भिणी भवेत् धारयेद्यदि कण्ठे च अथवा वामबाहुके यः पठेन्नियतो भक्त्या चैव विष्णुवद् भवेत् मृत्युव्याधिमयं तस्य नास्ति किञ्चिन्महीतले पठेद्वा पाठयेद्
पठेद्वापि शृणुयाक्षाभयेदपि सर्वपापविमुक्तस्तु लभते परमां गतिं विपतिसङ्कटे घोरे तथा च गहने वने राजद्वारे च नौकायां तथा चारणमध्यता पठनाद्धारणादस्य जयमाप्नोति निश्चितम् अपुत्रा च तथा बन्ध्या त्रिपक्षं शृणुयादपि सुपुत्रं लभते सातु दीर्घायुष्कं यशस्विनं शृणुयाद्यः शुद्धबुद्ध्या गौमासौ विप्रवक्रतः सर्वान् कामानवाप्नोति सर्वबन्धात् विमुच्यते मृतवत्सा जीववत्सा ऋगुयाद्याद रोगी रोगाद् विमुच्येत पठनन्मासमध्यतु लिखित्वा भूर्जपत्रे च अथवा ताडपत्रके स्थापयेन्नियतं गेहे नाग्निचौरभयं क्वचित् शृणुयाद्धारयेद्वापि पठेद्वा पाठयेदपि यः पुमान् सततं तस्मिन् प्रसन्ना सर्वदेवताः बहुना किमिहोक्तेन सर्वजीवेश्वरेश्वरी आद्या शक्तिः सदा लक्ष्मी भक्तानुग्रहकारिणी धारके पाठके चैव निश्चला निवसेत् ध्रुवम् ॐ कमलाय नमः ॐ कमलाय नमः ॐ कमलाय नमः ॐ ऐं ह्रीं श्रीं क्लीं हसौ जगत्प्रसूत्यै नमः ॐ अस्य श्रीमहालक्ष्मीमन्त्रस्य भृगुऋषिः निभृच्छन्दः श्रीमहालक्ष्मी देवता ह्रीं बीजं ह्रीं शक्तिः ऐं कीलकं श्रीलक्ष्मीप्रीत्यर्थे जपे विनियोगः ध्यानम् ॐ कान्त्या काञ्चनसन्निभां हिमगिरि प्रख्यैश्चतुर्भिर्गजैः हस्तोत्क्षिप्तहिरण्मयामृतघटैरासिच्यमानां श्रियं बिभ्राणां परमब्जयुग्मभयं हस्तैः किरीटोज्ज्वलां क्षौमाबद्धनितम्बबिम्बलसितां वन्दे चिन्तस्थिताम् ॐ ऐं ह्रीं श्रीं क्लीं हसौ जगत्प्रसूत्यै नमः कवचं लक्ष्मी मे चाग्रतः पातु कमला पातु पृष्ठतः नारायणी शीर्षदेशे सर्वाङ्गे श्रीस्वरूपिणी रामपत्नी प्रत्यङ्गे तु सदावतु रमेश्वरी विशालाक्षी योगमाया कौमारी चक्रिणी तथा जयदात्री धनदात्री आसाक्षमालिनी शुभा हरिप्रिया हरिरामा जयङ्करी महोदरी कृष्णपरायणा देवी श्रीकृष्णमनोमोहिनी जयङ्करी महारौद्री सिद्धिदात्री शुभङ्करी सुखदा मोक्षदा देवी चित्रकूटनिवासिनी भयं हरेत् सदा पायात् भवबन्धात् विमोचयेत् कवचं तु महापुण्यं यः पठेत् भक्तिसंयुतः त्रिसन्ध्यमेकसन्ध्यं वा मुच्यते सर्वसङ्कटात् पठनं कवचस्यास्य पुत्रधनविवर्धनं भीतिविनाशनं चैव त्रिषु लोकेषु कीर्तितं भूर्जपत्रे समालिख्य रोचना कुङ्कुमेन तु धारणात् गलदेशे च सर्वसिद्धिर्भविष्यति अपुत्रो लभते पुत्रं धनार्थीं लभते धनं मोक्षार्थी मोक्षमाप्नोति कवचस्य प्रसादतः गर्भिणीं लभते पुत्रं वन्ध्या च गर्भिणी भवेत्
धारयेद्यदि कण्ठे च अथवा वामबाहुके यः पठेन्नियतो भक्त्या चैव विष्णुवद् भवेत् मृत्युव्याधिमयं तस्य नास्ति किञ्चिन्महीतले पठेद्वा पाठयेद्वापि शृणुयाच्छावयेदपि सर्वपापविमुक्तस्तु लभते परमां गतिं विपतिसङ्कटे घोरे तथा च गहने वने राजद्वारे च नौकायां तथा चारणमध्यतः पठनाद्धारणादस्य जयमाप्नोति निश्चितम् अपुत्रा च तथा बन्ध्या त्रिपक्षं शृणुयादपि सुपुत्रं लभते सातु दीर्घायुष्कं यशस्विनं शृणुयाद्यः शुद्धबुद्ध्या गौमासौ विप्रवक्रतः सर्वान् कामानवाप्नोति सर्वबन्धाद् विमुच्यते मृतवत्सा जीववत्सा ऋगुयाद्याद् रोगी रोगाद् विमुच्येत पठनन्मासमध्यतु लिखित्वा भूर्जपत्रे च अथवा ताडपत्रके स्थापयेन्नियतं गेहे नाग्निचौरभयं क्वचित् शृणुयाद् धारयेद्वापि पठेद्वा पाठयेदपि यः पुमान् सततं तस्मिन् प्रसन्ना सर्वदेवताः बहुना किमिहोक्तेन सर्वजीवेश्वरेश्वरी आद्या शक्तिः सदा लक्ष्मी भक्तानुग्रहकारिणी धारके पाठके चैव निश्चला निवसेत् ध्रुवम् ॐ कमलाय नमः ॐ कमलाय नमः ॐ कमलाय नमः ॐ ऐं ह्रीं श्रीं क्लीं हसौ जगत्प्रसूत्यै नमः ॐ अस्य श्रीमहालक्ष्मीमन्त्रस्य भृगुऋषिः निवृच्छन्दः श्रीमहालक्ष्मीदेवता ह्रीं बीजं ह्रीं शक्तिः ऐं कीलकं श्रीलक्ष्मीप्रीत्यर्थे जपे विनियोगः ध्यानम् ॐ कान्त्या काञ्चनसन्निभां हिमगिरि प्रख्यैश्चतुर्भिर्गजैः हस्तोत्क्षिप्तहिरण्मयामृतघटैरासिच्यमानां श्रियं बिभ्राणां परमब्जयुग्मभयं हस्तैकिरीटोज्ज्वलां क्षौमाबद्धनितम्बबिम्बलसितां वन्दे रचिन्तस्थिताम् ॐ ऐं ह्रीं श्रीं क्लीं हसौ जगत्प्रसूत्यै नमः कवचं लक्ष्मी मे चाग्रतः पातु कमला पातु पृष्ठतः नारायणी शीर्षदेशे सर्वाङ्गे श्रीस्वरूपिणी रामपत्नी प्रत्यङ्गे तु सदावतु रमेश्वरी विशालाक्षी योगमाया कौमारी चक्रिणी तथा जयदात्री धनदात्री आसाक्षमालिनी शुभा हरिप्रिया हरिरामा जयङ्करी महोदरी कृष्णपरायणा देवी श्रीकृष्णमनोमोहिनी जयङ्करी महारौद्री सिद्धिदात्री शुभङ्करी सुखदा मोक्षदा देवी चित्रकूटनिवासिनी भयं हरेत् सदा पायात् भवबन्धात् विमोचयेत् कवचं तु महापुण्यं यः पठेत् भक्तिसंयुतः त्रिसन्ध्यमेकसन्ध्यं वा उच्यते सर्वसङ्कटात् पठनं कवचस्यास्य पुत्रधनविवर्धनं भीतिविनाशनं चैव त्रिषु लोकेषु कीर्तितं भूर्जपत्रे समालिख्य रोचना कुङ्कुमेन तु धारणात् गलदेशे च सर्वसिद्धिर्भविष्यति अपुत्रो लभते पुत्रं धनार्थीं लभते धनं मोक्षार्थी मोक्षमाप्नोति कवचस्य प्रसादतः
गर्भिणीं लभते पुत्रं वन्ध्या च गर्भिणी भवेत् धारयेद्यदि कण्ठे च अथवा वामबाहुके यः पठेन्नियतो भक्त्या चैव विष्णुवद् भवेत् मृत्युव्याधिमयं तस्य नास्ति किञ्चिन्महीतले पठेद्वा पाठयेद्वापि शृणुयाक्षाभयेदपि सर्वपापविमुक्तस्तु लभते परमां गतिं विपतिसङ्कटे घोरे तथा च गहने वने राजद्वारे च नौकायां तथा चारणमध्यतः पठनाद्धारणादस्य जयमाप्नोति निश्चितम् अपुत्रा च तथा वन्ध्या त्रिपक्षं शृणुयादपि सुपुत्रं लभते सातु दीर्घायुष्कं यशस्विनं शृणुयाद्यः शुद्धबुद्ध्या गौमासौ विप्रवक्रतः सर्वान् कामानवाप्नोति सर्वबन्धाद् विमुच्यते मृतवत्सा जीववत्सा ऋगुयाद्याद् रोगी रोगाद् विमुच्येत पठनन्मासमध्यतु लिखित्वा भूर्जपत्रे च अथवा ताडपत्रके स्थापयेन्नियतं गेहे नाग्निचौरभयं क्वचित् शृणुयाद् धारयेद्वापि पठेद्वा पाठयेदपि यः पुमान् सततं तस्मिन् प्रसन्ना सर्वदेवताः बहुना किमिहोक्तेन सर्वजीवेश्वरेश्वरी आद्या शक्तिः सदा लक्ष्मी भक्तानुग्रहकारिणी धारके पाठके चैव निश्चला निवसेत् ध्रुवम् ॐ कमलाय नमः ॐ कमलाय नमः ॐ कमलाय नमः ॐ ऐं ह्रीं श्रीं क्लीं हसौ जगत्प्रसूत्यै नमः ॐ अस्य श्रीमहालक्ष्मीमन्त्रस्य भृगुऋषिः निवृच्छन्दः श्रीमहालक्ष्मीदेवता श्रीं बीजं ह्रीं शक्तिः ऐं कीलकं श्रीलक्ष्मीप्रीत्यर्थे जपे विनियोगः ध्यानम् ॐ कान्त्या काञ्चनसन्निभां हिमगिरि प्रख्यैश्चतुर्भिर्गजैः हस्तोत्क्षिप्तहिरण्मयामृतघटैः राशिच्यमानां श्रियं बिभ्राणां वरमब्जयुग्मभयं हस्तैः किरीटोज्ज्वलां क्षौमाबद्धनितम्बबिम्बलसितां वन्दे चिन्तस्थिताम् ॐ ऐं ह्रीं श्रीं क्लीं हसौ जगत्प्रसूत्यै नमः कवचं लक्ष्मी मे चाग्रतः पातु कमला पातु पृष्ठतः नारायणी शीर्षदेशे सर्वाङ्गे श्रीस्वरूपिणी रामपत्नी प्रत्यङ्गे तु सदावतु रमेश्वरी विशालाक्षी योगमाया कौमारी चक्रिणी तथा जयदात्री धनदात्री आसाक्षमालिनी शुभा हरिप्रिया हरिरामा जयङ्करी महोदरी कृष्णपरायणा देवी श्रीकृष्णमनोमोहिनी जयङ्करी महारौद्री सिद्धिदात्री शुभङ्करी सुखदा मोक्षदा देवी चित्रकूटनिवासिनी भयं हरेत् सदा पायात् भवबन्धात् विमोचयेत् कवचं तु महापुण्यं यः पठेत् भक्तिसंयुतः त्रिसन्ध्यमेकसन्ध्यं वा मुच्यते सर्वसङ्कटात् पठनं कवचस्यास्य पुत्रधनविवर्धनं भीतिविनाशनं चैव त्रिषु लोकेषु कीर्तितं भूर्जपत्रे समालिख्य रोचना
कुङ्कुमेन तु धारणात् गलदेशे च सर्वसिद्धिर्भविष्यति अपुत्रो लभते पुत्रं धनार्थीं लभते धनं मोक्षार्थी मोक्षमाप्नोति कवचस्य प्रसादतः गर्भिणीं लभते पुत्रं वन्ध्या च गर्भिणी भवेत् धारयेद्यदि कण्ठे च अथवा वामबाहुके यः पठेन्नियतो भक्त्या चैव विष्णुवद् भवेत् मृत्युव्याधिमयं तस्य नास्ति किञ्चिन्महीतले पठेद्वा पाठयेद्वापि शृणुयाक्षावयेदपि सर्वपापविमुक्तस्तु लभते परमां गतिं विपतिसङ्कटे घोरे तथा च गहने वने राजद्वारे च नौकायां तथा चारणमध्यतः पठनाद्धारणादस्य जयमाप्नोति निश्चितम् अपुत्रा च तथा वन्ध्या त्रिपक्षं शृणुयादपि सुपुत्रं लभते सातु दीर्घायुष्कं यशस्विनं शृणुयाद्यः शुद्धबुद्ध्या गौमासौ विप्रवक्रतः सर्वान् कामानवाप्नोति सर्वबन्धात् विमुच्यते मृतवत्सा जीववत्सा ऋगुयाद्याद रोगी रोगाद् विमुच्येत पठनन्मासमध्यतु लिखित्वा भूर्जपत्रे च अथवा ताडपत्रके स्थापयेन्नियतं गेहे नाग्निचौरभयं क्वचित् शृणुयात् धारयेद्वापि पठेद्वा पाठयेदपि यः पुमान् सततं तस्मिन् प्रसन्ना सर्वदेवताः बहुना किमिहोक्तेन सर्वजीवेश्वरेश्वरी आद्या शक्तिः सदा लक्ष्मी भक्तानुग्रहकारिणी धारके पाठके चैव निश्चला निवसेत् ध्रुवम् ॐ कमलाय नमः ॐ कमलाय नमः ॐ कमलाय नमः ॐ ऐं ह्रीं श्रीं क्लीं हसौ जगत्प्रसूत्यै नमः ॐ अस्य श्रीमहालक्ष्मीमन्त्रस्य रघुऋषिः निवृच्छन्दः श्रीमहालक्ष्मीदेवता ह्रीं बीजं ह्रीं शक्तिः ऐं कीलकं श्रीलक्ष्मीप्रीत्यर्थे जपे विनियोगः ध्यानम् ॐ कान्त्या काञ्चनसन्निभां हिमगिरि प्रख्यैश्चतुर्भिर्गजैः हस्तोत्क्षिप्तहिरण्मयामृतघटैः राशिच्यमानां श्रियं बिभ्राणां परमब्जयुग्मभयं हस्तैः किरीटोज्ज्वलां क्षौमाबद्धनितम्बबिम्बलसितां वन्दे चिन्तस्थिताम् ॐ ऐं ह्रीं श्रीं क्लीं हसौ जगत्प्रसूत्यै नमः कवचं लक्ष्मी मे चाग्रतः पातु कमला पातु पृष्ठतः नारायणी शीर्षदेशे सर्वाङ्गे श्रीस्वरूपिणी रामपत्नी प्रत्यङ्गे तु सदावतु रमेश्वरी विशालाक्षी योगमाया कौमारी चक्रिणी तथा जयदात्री धनदात्री आसाक्षमालिनी शुभा हरिप्रिया हरिरामा जयङ्करी महोदरी कृष्णपरायणा देवी श्रीकृष्णमनोमोहिनी जयङ्करी महारौद्री सिद्धिदात्री शुभङ्करी सुखदा मोक्षदा देवी चित्रकूटनिवासिनी भयं हरेत् सदा पायात् भवबन्धात् विमोचयेत् कवचं तु महापुण्यं यः पठेत् भक्तिसंयुक्तः
संयुतः त्रिसन्ध्यमेकसन्ध्यं वा मुच्यते सर्वसङ्कटात् पठनं कवचस्यास्य पुत्रधनविवर्धनं भीतिविनाशनं चैव त्रिषु लोकेषु कीर्तितं भूर्जपत्रे समालिख्य रोचना कुङ्कुमेन तु धारणात् गलदेशे च सर्वसिद्धिर्भविष्यति अपुत्रो लभते पुत्रं धनार्थीं लभते धनं मोक्षार्थी मोक्षमाप्नोति कवचस्य प्रसादतः गर्भिणीं लभते पुत्रं वन्ध्या च गर्भिणी भवेत् धारयेद्यदि कण्ठे च अथवा वामबाहुके यः पठेन्नियतो भक्त्या चैव विष्णुवद् भवेत् मृत्युव्याधिमयं तस्य नास्ति किञ्चिन्महीतले पठेद्वा पाठयेद्वापि शृणुयाच्छावयेदपि सर्वपापविमुक्तस्तु लभते परमां गतिं विपतिसङ्कटे घोरे तथा च गहने वने राजद्वारे च नौकायां तथा चारणमध्यतः पठनाद्धारणादस्य जयमाप्नोति निश्चितम् अपुत्रा च तथा वन्ध्या त्रिपक्षं शृणुयादपि सुपुत्रं लभते सातु दीर्घायुष्कं यशस्विनं शृणुयाद्यः शुद्धबुद्ध्या गौमासौ विप्रवक्रतः सर्वान् कामानवाप्नोति सर्वबन्धात् विमुच्यते मृतवत्सा जीववत्सा ऋगुयाद्याद रोगी रोगाद् विमुच्येत पठनन्मासमध्यतु लिखित्वा भूर्जपत्रे च अथवा ताडपत्रके स्थापयेन्नियतं गेहे नाग्निचौरभयं क्वचित् शृणुयात् धारयेद्वापि पठेद्वा पाठयेदपि यः पुमान् सततं तस्मिन् प्रसन्ना सर्वदेवताः बहुना किमिहोक्तेन सर्वजीवेश्वरेश्वरी आद्या शक्तिः सदा लक्ष्मी भक्तानुग्रहकारिणी धारके पाठके चैव निश्चला निवसेत् ध्रुवम् ॐ कमलाय नमः ॐ कमलाय नमः ॐ कमलाय नमः ॐ ऐं ह्रीं श्रीं क्लीं हसौ जगत्प्रसूत्यै नमः ॐ अस्य श्रीमहालक्ष्मीमन्त्रस्य रघुऋषिः निवृच्छन्दः श्रीमहालक्ष्मी देवता श्रीं बीजं ह्रीं शक्तिः ऐं कीलकं श्रीलक्ष्मीप्रीत्यर्थे जपे विनियोगः ध्यानम् ॐ कान्त्या काञ्चनसन्निभां हिमगिरि प्रख्यैश्चतुर्भिर्गजैः हस्तोत्क्षिप्तहिरण्मयामृतघटैः राशिच्यमानां श्रियं बिभ्राणां परमब्जयुग्मभयं हस्तैः किरीटोज्ज्वलां क्षौमाबद्धनितम्बबिम्बलसितां वन्दे चिन्तस्थिताम् ॐ ऐं ह्रीं श्रीं क्लीं हसौ जगत्प्रसूत्यै नमः कवचं लक्ष्मी मे चाग्रतः पातु कमला पातु पृष्ठतः नारायणी शीर्षदेशे सर्वाङ्गे श्रीस्वरूपिणी रामपत्नी प्रत्यङ्गे तु सदावतु रमेश्वरी विशालाक्षी योगमाया कौमारी चक्रिणी तथा जयदात्री धनदात्री आसाक्षमालिनी शुभा हरिप्रिया हरिरामा जयङ्करी महोदरी कृष्णपरायणा देवी श्रीकृष्णमनोमोहिनी जयङ्करी महारौद्री सिद्धिदात्री शुभङ्करी सुखदा मोक्षदा देवी चित्रकूटनिवासिनी भयं हरेत् सदा
दुरापायात् भवबन्धात् विमुचयेत् कवचं तु महापुण्यं यः पठेत् भक्तिसंयुतः त्रिसन्ध्यमेकसन्ध्यं वा मुच्यते सर्वसङ्कटात् पठनं कवचस्यास्य पुत्रधनविवर्धनं भीतिविनाशनं चैव त्रिषु लोकेषु कीर्तितं भूर्जपत्रे समालिख्य रोचना कुङ्कुमेन तु धारणात् गलदेशे च सर्वसिद्धिर्भविष्यति अपुत्रो लभते पुत्रं धनार्थीं लभते धनं मोक्षार्थी मोक्षमाप्नोति कवचस्य प्रसादतः गर्भिणीं लभते पुत्रं वन्ध्या च गर्भिणी भवेत् धारयेद्यदि कण्ठे च अथवा वामबाहुके यः पठेन्नियतो भक्त्या चैव विष्णुवद् भवेत् मृत्युव्याधिमयं तस्य नास्ति किञ्चिन्महीतले पठेद्वा पाठयेद्वापि शृणुयाच्छावयेदपि सर्वपापविमुक्तस्तु लभते परमां गतिं विपतिसङ्कटे घोरे तथा च गहने वने राजद्वारे च नौकायां तथा चारणमध्यतः पठनाद्धारणादस्य जयमाप्नोति निश्चितम् अपुत्रा च तथा वन्ध्या त्रिपक्षं शृणुयादपि सुपुत्रं लभते सातु दीर्घायुष्कं यशस्विनं शृणुयाद्यः शुद्धबुद्ध्या गौमासौ विप्रवक्रतः सर्वान् कामानवाप्नोति सर्वबन्धात् विमुच्यते मृतवत्सा जीववत्सा ऋगुयाद्याद् रोगी रोगाद् विमुच्येत पठनन्मासमध्यतु लिखित्वा भूर्जपत्रे च अथवा ताडपत्रके स्थापयेन्नियतं गेहे नाग्निचौरभयं क्वचित् शृणुयाद् धारयेद्वापि पठेद्वा पाठयेदपि यः पुमान् सततं तस्मिन् प्रसन्ना सर्वदेवताः बहुना किमिहोक्तेन सर्वजीवेश्वरेश्वरी आद्या शक्तिः सदा लक्ष्मी भक्तानुग्रहकारिणी धारके पाठके चैव निश्चला निवसेत् ध्रुवम् ॐ कमलाय नमः ॐ कमलाय नमः ॐ कमलाय नमः ॐ ऐं ह्रीं श्रीं क्लीं हसौः जगत्प्रसूत्यै नमः।